पद्मवर्णाभरणीं सुवर्णरचितस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मवावह तामावाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम् अश्वपूर्वामृतमद्यां हस्तिनाथा प्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारमर्दाञ्जलन्तीं तृप्तां तर्पयन्तीं पद्मासनस्थां पद्मे स्थितां पद्मवर्णां तामिहोपाहे श्रियं चन्द्राभासामि सज्वलन्तीं श्रियं लोकदेवचष्टामदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीणे सुतां वृणे आदित्यवर्णो तपसोऽधिजातो वनस्पतिस्तक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायस्य बाह्यलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च वर्णासः प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां लक्ष्मीं नाशयाम्यहम् आपूति समृद्धिं च सर्वानुत्वे गृहात् गन्धद्वारां दुरादर्श्यां नित्यपुष्टां कर्षिणीम् ईश्वरीगं सर्वभूतानां तामिहोपाह्ये श्रियं मनसैव देवताः पद्मानने पद्मोरु पद्माक्षी पद्मसम्भवे त्वां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी धनधायी महाधने धनमे जुषतां देवीं सर्वकामान् च देहि मे पुत्रपौत्रं धनं धान्यं हस्वस्वादिकवेरथं सजना भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनवसुः धनमिन्द्रो बृहस्पतिर्धनं धनमस्नुते सूर्याभां श्रीमीश्वरीं चन्द्रसूर्याग्नियोजनाम्